इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमशून्यो घृताशीरचलश्चलः। सुवर्णवर्णः इति तत्र आद्यं नाम सुवर्णस्य वर्ण इव वर्णः यस्य सः सुवर्णवर्णः इति तत्र विग्रहः। सुवर्णशब्दस्य अर्थस्तु प्रसिद्धः। सुवर्णस्य यादृशो वर्णः तादृशवर्णवान् इत्यनेन अभिप्रायेण भगवान् स्तूयते सुवर्णवर्णः इति। शोभनो वर्णः अस्य इति सुवर्णम् इति प्रथमतः सुवर्णशब्दः निष्पादनीयः। वृञ्धातोः न प्रत्ययं कृत्वा सु इति च योजयित्वा सुवर्णम् इति पदं लम्भनीयम्। अनन्तरं पूर्वोक्तरीत्या सुवर्णस्य वर्ण इव वर्णः अस्य इति सुवर्णवर्णः इति शब्दः आनेतव्यः। सुवर्णवर्णाय नमः। हेमांगः इति तदनन्तरं हेमसदृशम् अङ्गम् अस्य अस्ति इति हेमांगः। हेमशब्दस्यापि पुनः सुवर्णमित्येव अर्थः। हेम हेमनी हेमानि इति नपुंसकलिङ्गशब्दः। हि गतौ इति धातोः मनिन् प्रत्यये हेमशब्दः निष्पद्यते। मनिनन्तशब्दः अयं हेमशब्दः। अङ्गधातोः अच् प्रत्यये अङ्गम् इति भवति। हेम्न इव हेम्नः अङ्गमिव हेम्नः इव अङ्गं यस्य सः हेमाङ्गः। एष हिरण्मयः पुरुषः हिरण्यश्मश्रुः आप्रणखात् सर्व एव सुवर्णः इत्यादि श्रुतौ वर्तते। हिरण्यश्मश्रुः हिरण्यकेशः आप्रणखात् सर्व एव सुवर्णः इत्येवं परमात्मनः वर्णनम् उपनिषत्सु उपासनार्थं कृतं वर्तते। तदेव मनसि निधाय इदं नाम प्रयुक्तम् इति वयं चिन्तयामः। हेमाङ्गः इति हेमाङ्गाय नमः। अनन्तरं वराङ्गः इति वृञ्धातोः अप् प्रत्यये वरम् इति शब्दः। वराणि अङ्गानि अस्य इति वराङ्गः। वरम् इत्यस्य उत्कृष्टं शोभनम् इत्यर्थः। एवञ्च वराणि अङ्गानि यस्य सः वराङ्गः उत्कृष्ट अङ्गयुक्तः इत्यर्थो भवति। वराङ्गाय नमः। तदनन्तरं चन्दनाङ्गदी इत्यस्ति। चन्दनानि अङ्गदानि यस्य सः चन्दनाङ्गदी इति। चन्दनमिव आह्लादकानि अङ्गदानि चन्दनाङ्गदानि तानि अस्य वर्तन्ते इति अयं भगवान् चन्दनाङ्गदी इति स्तूयते। अङ्गदम् इत्यस्य तत्र देङ् त्राणे इति धातोः कप्रत्ययं कृत्वा अङ्गदं। चदि आह्लादने इति धातोः कर्तरि ल्युटु प्रत्ययं कृत्वा चन्दनम् इति शब्दो भवति। तानि दयते अङ्गानि दयते। अङ्गशब्दः आदौ निष्पादनीयः। अङ्गधातोः अच् प्रत्ययं कृत्वा अङ्गशब्दं निष्पाद्य अङ्गं दयते अथवा अङ्गानि दयते इत्यङ्गदः इति अङ्गदशब्दस्य व्युत्पत्तिः। देङ् त्राणे इति धातुः कप्रत्ययः। एवञ्च आभरणविशेषः अङ्गदशब्देन उच्यते। चन्दनानि अङ्गदानि यस्य सः चन्दनाङ्गदी इति भगवान् वर्ण्यते। चन्दनाङ्गदिने नमः इति चतुर्थ्यां प्रयोक्तव्यं। वीरः इति वीरधातोः निजन्तं कृत्वा अच् प्रत्यये वीराः इति। वीरयते वीराः वीर्यवन्तः इत्यर्थो भवति। वीरान् हन्ति इति वीरः। वीरान् हन्ति इति वीरः। ये वीराः भवन्ति दुर्जयाः क्लेशेनैव जेतुं शक्याः रागद्वेषादयः ततो गत्वा वीराः इति काल्पनिकभाषया उच्यते। तान् हन्ति नाशयति इति वीरः। हन् धातोः क्युबन्तशब्दः अयं। वीरघ्ने नमः इति चतुर्थ्यां भवति। विषमः इति तदनन्तरं विगतः समः अस्य इति विषमः। तकारस्य षत्वं भवति। समधातोः अच् प्रत्यये समः इति शब्दः तुल्यः इत्येकः अर्थः वर्तते।
परमात्मा इति च अपरः अर्थः वर्तते। प्रकृते तुल्यशब्दं तुल्यार्थकं शब्दं स्वीकुर्मः तर्हि अस्य अनेन तुल्यः कश्चिदपि न भवति इति कृत्वा अयं सर्वेषाम् अपेक्षया विलक्षणः भवति भगवान् लोकोत्तरः भवति इत्यभिप्रायेण विषमः इति पदं प्रयुक्तम् अत्र विषमाय नमः। शून्यः इति एतदनन्तरं शून्यो नाम निर्धर्मकः इत्यर्थः। भगवतः वस्तुगत्या शास्त्रैकवेद्यं स्वरूपं निर्गुणं स्वरूपं वर्तते, पारमार्थिकं स्वरूपं वर्तते इति कृत्वा जातिगुणादयः ये ये विशेषाः धर्माः अत्र न वर्तन्ते इति कृत्वा भगवान् शून्यः इति गीयते। निर्धर्मकः निर्गुणः इत्यर्थः इति विवक्षा वर्तते। अनया विवक्षया शून्यः इति शब्दः प्रयुक्तः वर्तते। श्वन धातोः कनिन् प्रत्यये श्वा इति शब्दः भवति। तस्मै हितम् इति शून्यम् इति शून्यशब्दस्य रिक्तदेशः इत्यर्थः। यत्प्रत्ययः भवति यत्प्रत्ययो भवति तदानीं शून्यम् इति यत्प्रत्ययान्तशब्दः शून्यः इति प्रकृते पुल्लिङ्गशब्दः भगवत्स्तुत्यर्थं प्रयुक्तः। शून्याय नमः। घृताशीः इति तदनन्तरं घृताः आशिषः अस्य इति घृताशीः। घृताः इत्यस्य नष्टाः इत्यर्थः। विगलिताः नष्टाः। आशिषः प्रार्थनाः अस्य इति घृताशीः। अस्य भगवतः कापि प्रार्थना नास्ति। यतोहि प्रार्थना कस्य भवति? येन प्राप्तव्यं किञ्चित् अवशिष्यते तस्यैव प्रार्थना भवति। भगवतस्तु न किञ्चित् प्राप्तव्यं वर्तते अवाप्तसमस्तकामत्वात्। अतो हेतोः भगवान् न किञ्चित् प्रार्थयते इति। यस्य प्रार्थनाः विनष्टाः प्रार्थनाः न भवन्ति इति स भगवान् घृताशीः इति। घृ धातोः अयं कृतप्रत्यये कृते घृता इति शब्दो भवति। घृ क्षरणदृप्त्योः इति धातुः। क्षरणं नाशः, नाशार्थे घृ धातुः वर्तते। तदादाय इव अयम् अर्थः वर्णितः। एवम् आशीः इत्यत्र आशीः आशिषौ आशिषः इति षकारान्तशब्दो भवति। तदर्थं प्रथमतः आङ् उपसर्गपूर्वक शासधातोः इच्छायां क्विप्रत्ययं कृत्वा आशासः इति शब्दः सम्पादनीयः। तस्य ईत्वं कृत्वा आशीः इति रूपं निष्पादनीयम्। अनन्तरं पूर्वोक्तरीत्या घृताः आशिषः अस्य इति घृताशीः इति। घृताशिषे नमः इति चतुर्थ्यां भवति। अचलः न चलति इति अचलः। न चलति चलसञ्चलने इति धातोः अच् प्रत्यये चलः इति। न चलः अचलः। निश्चलः इत्युच्यते। चलनशून्यः एकरूपेण सर्वदा स्थितिमान् भगवान् अचलः इति स्तूयते। अचलाय नमः। अनन्तरं चलः इति यत् किञ्चित् चलति तत्सर्वं जगत्, चलनात्मकं जगत् सर्वं भगवत्स्वरूपमिति आरोपं कृत्वा भगवान् स्तूयते। चलः चलधातोः अच् प्रत्ययः चलः इति भवति। चलाय नमः इति सर्वाणि नामानि अत्र व्याख्यातानि।